समर्पणपद्धतिः चतुर्थी। भजामः पादुकेयाभ्यां भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्तानिकमकल्पयत्। भजामः पादुकेयाभ्यां भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्तानिकमकल्पयत्। राज्यं विहाय रघुवंशमहीपतीनां पौरांश्च पादरसिकान् पृथिवीं च रक्तां त्वामेव हन्त चरणावनि सम्प्रयास्यन् आलम्बत प्रथममुत्तरकोसलेन्द्रः। प्राप्ते प्रयाणसमये मणिपादरक्षे पौरानवेक्ष्य भवती करुणप्रलापान् मञ्जुप्रणादमुखरा विनिवर्तनार्थं रामं पदग्रहणपूर्वमया च तेव। मत्वा तृणाय भरतो मणिपादरक्षे रामेण तां विरहितां रघुराजधानीं त्वामेव सप्रणयमुज्जयिनीमवन्तीं मेने महोदयमयीं मधुरामयोध्यां रामात्मनः प्रतिपदं मणिपादरक्षे विश्वम्भरस्य वहनेन परीक्षितां त्वां विश्वस्य देवि वहने विनिवेशयिष्यन् विस्रब्ध एव भरतो भवतीं ययाचे। भक्त्या परं भवतु तद्भरतस्य साधोः त्वत्प्रार्थनं रघुपतौ मणिपादरक्षे। केनाशयेन स मुनिः परमार्थदर्शी भद्राय देवि जगतां भवती भवादीत्। रामे वनं व्रजति पङ्क्तिरथे प्रसुप्ते राज्यापवादचकिते भरते तदानीम् आश्वासयेत् कैवकोसलवासिनस्तान् सीतेव चेत्त्वमपि साहसवृत्तिरासीः। पादावनि प्रभवतो जगतां त्रयाणां रामादपि त्वमधिका नियतं प्रभावात्। नो चेत् कथं नु भरतस्य तमेव लिप्सोः प्रत्यायनं परिपणं भवती भवित्री। मन्ये नियुज्य भवतीं मणिपादरक्षे पार्ष्णिग्रहस्य भरतस्य निवारणार्थं रत्नाकरं सपदि गोष्पदयन् विजिज्ञे रामः क्षणेन रजनीचरराजधानीं। पादावनि प्रभुतरान् अपराधवर्गान् सोढुं क्षमा त्वमसि मूर्तिमती क्षमैव। यत्त्वां विहाय निहताः परिपन्थिनस्ते देवेन दाशरथिना दशकण्ठमुख्याः। वाक्ये गरीयसि पितुर्विहितेऽप्यतृप्त्या मातुर्मनोरथमशेषमवन्ध्ययिष्यन्। मन्ये तदा रघुपतिर्भरतस्य तेने मातस्त्वयैव मणिमौलिनिवेशलक्ष्मीम्। पादाम्बुजाद्विगलितां परमस्य पुंसः त्वामादरेण विनिवेश्य जटाकलापे अङ्गीचकार भरतो मणिपादरक्षे गङ्गाधिरूढशिरसो गिरिशस्य कान्तिम्। अविकलमधिकर्तुं रक्षणे सप्तलोक्या रघुपतिचरणेनन्यस्तदिव्यानुभावा अभजत भरतस्त्वामञ्जसा पादरक्षे मणिमकुटनिवेश त्यागधन्येन मूर्ध्ना। इयमविकलयोगक्षेमसिद्ध्यै प्रजानाम् अलमिति भरतेन प्रार्थितामादरेण। रघुपतिरधिरोहन् अभ्यषिञ्चत् स्वयं त्वां चरणनखमणीनां चन्द्रिका निर्झरेण। प्रणयिनि पदपद्मे गाढमाश्लिष्यति त्वां विधिसुतकथितं तद्वैभवं ते विदन्तः। अनुदिनमृषयस्त्वामर्चयन्त्यग्न्यगारे रघुपतिपदरक्षे रामगिर्याश्रमस्थाः।
नियतमधिरुरोह त्वामनाधेयशक्तिं निजचरणसरोजे शक्तिमाधातु कामः स कथमितरथा त्वां न्यस्य रामो विजह्रे दृशदुपचितभूमौ दण्डकारण्यभागे रघुपतिपदपद्माद्रत्नपीठे निवेष्टुं भरतशिरसि लग्नां प्रेक्ष्य पादावनित्वां परिणतपुरुषार्थः पौरवर्गस्वयं ते विधिमभजत सर्वो वन्दिवैताళिकाना अनन्यराजन्यनिदेशनिष्ठा चकार पृथ्वीं चतुरर्णवान्तां भ्रातुर्ययासोर्भरतस्तदा त्वां मूर्ध्ना वहन्मूर्तिमतीमविज्ञाम् मूर्तिमतीमिवाज्ञां यद्भ्रात्रे भरताय रङ्गपतिना रामत्वमातस्तुषा नित्योपास्य निजाङ्घ्रिनिष्क्रियतया निश्चित्य विश्राणितं योगक्षेमवहं समस्तजगतां यद्गीयते योगिभिः पादत्राणमिदं मितं पचकथामह्नाय मे निह्नुताम् भरतस्येव ममापि प्रशमितविश्वापवाददुर्जाता शेषेव शिरसि नित्यं विहरतु रघुवीरपादुके भवति भरतस्येव ममापि प्रशमितविश्वापवाददुर्जाता शेषेव शिरसि नित्यं विहरतु रघुवीरपादुके भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समर्पणपद्धतिः चतुर्थी।